Bhagavatam canto 3 chapter 1. Bhagavatam സ്കന്ധം 3 അധ്യായം 1. ശ്രീശുക ഉവാച ഏവമേതത് പുരാ പൃഷ്ടോ മൈത്രേയോ ഭഗവാൻ കില ക്ഷത്രാവനം പ്രവിഷ്ടേന ത്യക്ത്വാ സ്വഗൃഹമൃദ്ധിമത് യദ്വാ അയം മന്ത്രകൃദ്വാ ഭഗവാനഖിലേശ്വരഃ പൗരവേന്ദ്രഗൃഹം ഹിത്വാ പ്രവിവേശാത്മസാത്കൃതം. രാജോവാച കുത്ര ക്ഷത്തുർഭഗവതാ മൈത്രേയേണാസസംഗമഃ കദാ വാ സഹ സംവാദയേതദ്വർണയന പ്രഭോ നഹ്യൽപാർത്ഥോദയസ്തസ്യ വിദുരസ്യാമലാത്മനഃ തസ്മിൻ വരീയസി പ്രശ്നഃ സാധുവാദോപബൃംഹിതഃ. സൂത ഉവാച സ ഏവം ഋഷിവര്യോയം പൃഷ്ടോ രാജ്ഞാ പരീക്ഷിത പ്രത്യാഹതം സുബഹുവിത് പ്രീതാത്മാ ശ്രൂയതാമിതി. ശ്രീശുക ഉവാച യദാ തു രാജാ സ്വസുതാന സാധൂൻ പുഷ്ണന്ന ധർമ്മേണ വിന്യഷ്ടദൃഷ്ടിഃ ഭ്രാതുര്യവിഷ്ടസ്യ സുതാൻ വിബന്ധൂൻ പ്രവേശ്യ ലാക്ഷാഭവനേ ദദാഹ. യഥാ സഭായാം ഗുരുദേവദേവ്യാ കേശാഭിമർശം സുതകർമ്മഗർഹ്യം നവാരയാമാസ നൃപസ്നുഷായാ സ്വാശ്രൈർഹരന്ത്യാ കുജകുങ്കുമാനി. ദ്യൂതേ ത്വധർമ്മേണ ജിതസ്യ സാധോ സത്യാവലംബസ്യ വനാഗതസ്യ നയാചതോദാ സമയേന ദായം തമോജുഷാണോ യദജാതശത്രോഃ. യദാ ജപാർത്ഥ പ്രഹിതഃ സഭായാം ജഗദ്ഗുരുർയാനി ജഗാത കൃഷ്ണഃ നദാനി പുംസാമമൃതായനാനി രാജോരുമേനേ ക്ഷതപുണ്യലേശഃ. യദോ ബഹൂദോ ഭവനം പ്രവിഷ്ടോ മന്ത്രായ പൃഷ്ഠ കില പൂർവജേന അദാഹ തന്മന്ത്രദൃശാം വരീയാൻ യന്മന്ത്രിണോ വൈദുരികം വദന്തി. അജാതശത്രോ പ്രതിയച്ഛദായം തിദിക്ഷതോ ദുർവിഷഹം തവാഗഹ സഹാനുജോ യത്ര വൃഗോദരാഹി ശ്വസൻ ഋഷായ ത്വമലം ബിഭേഷി. പാർത്ഥാംസ്തു ദേവോ ഭഗവാൻ മുകുന്ദോ ഗൃഹീതവാൻ സക്ഷിതി ദേവദേവഃ ആസ്തേ സ്വപുര്യാം യദു ദേവദേവോ വിനിർജിതാശേഷനൃദേവദേവഃ. സ ഏഷ ദോഷപുരുഷദ്വിഡാസ്തേ ഗൃഹാൻ പ്രവിഷ്ടോ യമപത്യമത്യാ പുഷ്ണാസി കൃഷ്ണാദ്വിമുഖോ ഗദശ്രീസ്ത്രജാശ്വശൈവം കുലകൗശലായ. ഇത്യൂജിവാംസ്തത്ര സുയോധനേന പ്രവൃത്തകോപസ്ഫുരിതാധരേണ അസത്കൃതസൽപൃഹണീയശീലക്ഷത്താസഹർണാനുജസൗബലേന കയേന മാത്രോപജുഹാവജിഹ്മം ദാസ്യാസുദം യദ്ബലിനൈവ പുഷ്ടഃ തസ്മിൻ പ്രദീപഃ പരഹൃത്യ ആസ്തേ നിർവാസ്യതാമാശു പുരാശ്വസാനഃ. സ യുദ്ധമദ്യുൽബണകർണബാണൈർഭ്രാതു പുരോ മർമ്മസു താഡിതോവി സ്വയം ധനുർദ്വാരി നിധായ മായാം ഗതവ്യതോ യാതുരുമാനയാനഃ. സ നിർഗത കൗരവ പുണ്യലബ്ധോ ഗജാഹ്വയാത് തീർത്ഥപദപദാനി അന്വാക്രമത് പുണ്യചികീർഷയോർവ്യാം സ്വധിഷ്ഠിതോ യാനി സഹസ്രമൂർത്തിഃ. പുരേഷു പുണ്യോപവനാദ്രികുഞ്ചേഷ്വപംഗതോ യേഷു സരിത്സരത്സു അനന്തലിംഗൈ സമലം കൃതേഷു ചചാരതീർത്ഥായതനേഷ്വനന്യഃ. गाम्भर्यडन्मेद्यविविक्तवृत्तिः सदा प्लुतोधशयनोऽवधूतः। अलक्षितस्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि। चित्तं व्रजन् भारतमेव वर्षं कालेन यावद्गतवान् प्रभासं तावच्च शासक्षितिमेघचक्रामेकादपत्रामजितेन पार्थः। तत्रादशुश्रावसुहृद्विनष्टिं वनं यदा वेणुजवह्निसंश्रयम् संस्प्रद्धया दग्धमदानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीम्। तस्यां त्रितस्योशनसो मनोश्च पृथोरथाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवां गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे। अन्यानि चेह द्विजदेवदेवैकृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्गितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति। तदस्त्वदिव्रज्य सुराष्ट्रमृद्धं सौवीरमल्स्यान् कुरुजाङ्गलांश्च कालेन तावद्यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श। स वासुदेवानुचरं प्रशान्तं बृहस्पदे प्राप्तनयं प्रदीतम् आलिङ्ग्य गाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानाम्। कच्चित् पुराणौ पुरुषौ स्वनाभ्यपात्मानुवृत्त्येह किलावतीर्णौ आसादौर्व्याकुशलं विधाय कृतक्षणौ कुशलं शूरगेहे। कच्चित् गुरूणां परमः सुहृन्नो वामः स आस्ते सुखमङ्गशौरिः। यो वै स्वसॄणां पितृवद्ददादिवरान्वदान्यो वरदर्पणेन। कच्चिद्वरूदाधिपतिर्यदूनां प्रद्युम्न आस्ते सुखमङ्गवीरः। यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे। कच्चित् सुगं सात्वदवृष्णिभोजदाशार्ककाणामधिपः स आस्ते। यमभ्यषिञ्जच्छतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात्। कच्चिद्धरे सौम्यसुदःसदृक्ष आस्ते गृणीरधिनां साधु साम्भः। असूदयं जाम्बवती वृताढ्या देवङ्गुहं योऽम्बिकया धृतोऽग्रे। क्षेमं स कच्चिद्युयुधान आस्ते यः फाल्गुनाल्लब्धधनोरहस्यः। लेभेञ्जसाधोक्षजसेवयैव गतिं ददीयां यदिभिर्दुरावाम्। कच्चिद्बुधः स्वस्त्यनमीव आस्ते शोबल्कपुत्रो भगवत्प्रपन्नः। यः कृष्णपादाङ्गितमार्गपां सुष्वचेष्टतः प्रेमविभिन्नधैर्यः। कच्चिच्छिवं देवगभोजपुत्र्या विष्णुप्रजाया इव देवमाधुः। या वै स्वगर्भेण ददार देवं त्रयी यदा यज्ञविधानमर्थम्। अभिस्विदास्ते भगवान् सुखं वो यः सात्वदां कामदुःखो निरुद्धः। यमामनन्दे स्मः शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम्। अभिस्विदन्ये च निजात्मदैवमनन्यवृत्त्या समनुव्रताये। हृदीकसत्यात्मजचारुदेष्णगदादय स्वस्ति चरन्ति सौम्य। अभिस्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपादिसेतुं दुर्योधनोतप्यदयत्सभायां साम्राज्यलक्ष्म्यां विजयानुवृत्त्या। किं वा कृदाघोष्वकमत्यमर्षी भीमो हि वद्धीर्कतमं व्यमुञ्जत् यस्याङ्घ्रिपादं रणभूर्नसेहे मार्गं गदायाश्चरदो विचित्रम्। कच्चिद्यशोधारथयोधपानां गाण्डीवधन्वोपरदारिरास्ते अलक्षितो यच्चरकूडर्गूढो मायागिरादो गिरिशस्तुतोष। यमावुतस्वित्तनयौ पृथाया पार्थैर्वृधौ पक्ष्मभिरक्षिणीव रेमादवुद्धाय मृदे स्वरिग्धं परासुपर्णा विवज्रिवक्त्रा। अहो पृथाभिध्रियतेर्भगार्थे राजर्षिवर्येण विनाभितेन यस्त्वेकवीरोधिरथो विजिज्ञे धनुर्द्वितीय ककुभश्चतस्रः। सौम्यानुशोचे तमदपदन्तं भ्रात्रे परे।